ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्ति भेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। शङ्करं शङ्कराचार्यं केशवं बादरायणम् सूत्रभाष्यकृतो वन्दे भगवन्तौ पुनः पुनः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। नत्वा श्रीभारती तीर्थविद्यारण्यमुनीश्वरो नत्वा श्री भारती तीर्थविद्यारण्यमुनीश्वरो अधीमहे पञ्चदशीं कैवल्यपदसिद्धये अधीमहे पञ्चदशीं कैवल्यपदसिद्धये। चित्रदीपप्रकरणम् 18तम श्लोकः। कूटस्थो ब्रह्मजीवेशाभित्येवं चिच्चतुर्विधा कूटस्थो ब्रह्मजीवेशा इत्येवं चिच्चतुर्विधा घटाकाशमहाकाशौ जलाकाशाभ्रखे यथा घटाकाशो जलाकाशाभ्रखे यथा घटावच्छिन्नखे नीरं यत्तत्र प्रतिबिम्बितः घटावच्छिन्नके नीरं यत्तत्र प्रतिबिम्बितः साभ्रनक्षत्र आकाशो जलाकाश उदीर्यते साभ्रनक्षत्र आकाशो जलाकाश उदीर्यते
महाकाशस्य मध्ये यन्मेघमण्डलमीक्ष्यते महाकाशस्य महाकाशस्य मध्ये मध्ये यन्मेघमण्डलमीक्ष्यते यन्मेघमण्डलमीक्ष्यते प्रतिबिम्बितया तत्र मेघाकाशो जले स्थितः प्रतिबिम्बतया प्रतिबिम्बतया तत्र तत्र मेघाकाशो मेघाकाशो जले जले स्थितः स्थितः मेघांशरूपमुदकं तुषाराकारसंस्थितम् मेघांशरूपमुदकं अंशरूपमुदकं तुषाराकारसंस्थितम् तुषाराकारसंस्थितम् तत्र प्रतिबिम्बोऽयं नीरत्वादनुमीयते तत्र तत्र प्रतिबिम्बोऽयं प्रतिबिम्बोऽयं नीरत्वादनुमीयते नीरत्वादनुमीयते अधिष्ठानतया देहद्वयावच्छिन्नचेतनः अधिष्ठानतया अधिष्ठानतया देहद्वयावच्छिन्नचेतनः देहद्वयावच्छिन्नचेतनः कूटवन्निर्विकारेण स्थितः कूटस्थ उच्यते कूटवन्निर्विकारेण कूटवन्निर्विकारेण स्थितः स्थितः कूटस्थ कूटस्थ उच्यते उच्यते कूटस्थे कल्पिता बुद्धिस्तत्र चित्प्रतिबिम्बकः कूटस्थे कूटस्थे कल्पिता कल्पिता बुद्धिस्तत्र बुद्धिस्तत्र चित्प्रतिबिम्बकः चित्प्रतिबिम्बकः प्राणानां धारणा जीवः संसारेण स युज्यते प्राणानां प्राणां धारणात् जीवः संसारेण संसारेण स स युज्यते उच्यते चत्वारः आकाशः दृष्टान्तपक्षे धार्ष्टान्तपक्षे चतुर्धा चित् जलाकाशः घटाकाशः महाकाशः अभ्रकाशः अथवा मेघाकाशः इति चत्वारः आकाशाः कूटस्थः ब्रह्म जीव ईश इति चित् चतुर्विधा जलाकाशः कः इति पृच्छेत् घटावच्छिन्न आकाशे यत् नीरं साभ्रनक्षत्रम् आकाशः तत्र प्रतिबिम्बितं भवति सः जलाकाशः महाकाशः कः महाकाशस्य महाकाशः तत्तु अनन्तरमुच्यते मेघाकाशः 20तम श्लोके मेघाकाशः कः इति पृच्छेत् महाकाशस्य मध्ये यत् मेघमण्डलं ईक्ष्यते तस्मिन् मेघमण्डले सूक्ष्म जलबिन्दुषु प्रतिबिम्बितया यः आकाशः भासते सः आकाशः मेघाकाशः अभ्रक इति अभ्रकम् कथं कथं मेघाकाशः कथं
मेघेषु कथम् आकाशस्य प्रतिबिम्बः भवति इति पृच्छेत् तत्र उच्यते तत्र सूक्ष्मरूपेण उदकम् अस्ति जलम् अस्ति मेघेषु तत्र तस्मिन् उदके नीरत्वात् आकाशस्य प्रतिबिम्बः अनुमीयते अतः मेघाकाशः सम्भवति मेघाकाशः अस्ति तद्वत् दार्ष्टान्ते कूटस्थः कः इति पृच्छेत् देहद्वया देहद्वयाचिन्नचेतनः देहद्वयाचिन्नचेतनः इति बहुव्रीहि समासः देहद्वयै देहद्वयेन अवच्छिन्नः चेतनः यः सः कूटस्थः स्थूल सूक्ष्म शरीराभ्याम् अवच्छिन्नं चैतन्यं तदेव अधिष्ठानतया वर्तते चैतन्यम् अधिष्ठानतया कूटवत् निर्विकारेण कूटवत् निर्विकारेण अधिष्ठानतया कूटवत् निर्विकारेण भवति यः स्थूल शरीराभ्याम् अवच्छिन्न चैतन्यं सः कूटस्थः कूटस्थ चैतन्यम् अवच्छिन्नः आत्मा कूटस्थः इति उच्यते कूटस्थ चैतन्यम् कूटस्थे कल्पिता बुद्धिः अस्मात् श्लोकात् आरभ्य पठनीयः इदानीं कूटस्थ यद्यपि गतवर्गे दृष्टः किन्तु न तु विस्तारेण कूटस्थः कः इति पूर्वश्लोके उक्तम् कूटस्थः कः शरीरद्वयं स्थूलशरीरं तथा सूक्ष्मशरीरम् इति शरीराभ्यां स्थूल सूक्ष्म शरीराभ्यां यत् चैतन्यम् अवच्छिन्न चैतन्यं यः अवच्छिन्न चैतन्यं तदेव उक्तः देहद्वयावच्छिन्न चेतनः चैतन्यस्य विकारः न संभवति यत् चैतन्यं पूर्णं ब्रह्मचैतन्यं किन्तु स्थूल सूक्ष्म शरीराभ्याम् अवच्छिन्नवत् भवति सः कूटस्थः इति उच्यते कूटस्थे बुद्धिः कल्पिता वर्तते कूटस्थे कल्पिता बुद्धिः तत्र बुद्धौ यः चित् प्रतिबिम्बकः इत्युक्ते चैतन्य आभासः अस्ति सः प्राणानां धारणात् जीवः भवति सः संसारेण युज्यते अन्धिकूटस्था अधिष्ठान चैतन्यम् बुद्धिः अध्यस्था भवति बुद्धि is superimposed the reflection of kutastha चित प्रतिबिंबकः in the buddhi ततो प्राणानां धारणात् जीवः the reflection of kutastha in the buddhi तत्र चित् प्रतिबिंबकः प्राणानां धारणात् sustained by the pranam the jivaha चित् प्रतिबिंबकः is called जीवः सः संसारेण युज्यते
अत्र चित् प्रतिबिम्बक इति उक्तत्वात् प्रतिबिम्बवादः प्रतिबिम्बवादः अस्ति, आभासवादः, प्रतिबिम्बवादः, अवच्छेदवादः इति इति प्रक्रियाः वर्तन्ते। तेन जीवः कथं भवति, जीवः ईश्वरः इति इति एतैः वादैः आचार्याः अस्माकं परम्परायां जीव ईश्वर भेदाः कथं कल्पितं भवति इति कथयन्ति। अत्र बुद्धेः कल्पितत्वं शुद्धचैतन्यम् अस्ति, कूटस्थचैतन्यम् अस्ति, किन्तु अविद्या कारणात् तस्मिन् शुद्धे चैतन्ये कूटस्थे बुद्धिः अंतःकरणं तत्र एव प्रतिबिम्बः भवति चैतन्यस्य। बुद्धिः कल्पिता अस्ति, कूटस्थे कल्पिता बुद्धिः। अतः बुद्धिः उपाधिः भवति। बुद्धि उपाद्या अवच्छिन्नं चैतन्यम्। बुद्धि उपाद्या अवच्छिन्नं, यद्यपि चैतन्यं कदापि अवच्छिन्नं न भवति, कैनॉट बी कंडीशन, तथापि इव इति बुद्धि उपादिना कूटस्थ चैतन्यम् अवच्छिन्नम् इव दृश्यते। अतः बुद्धिः कल्पिता, कूटस्थे बुद्धिः कल्पिता। इन द कूटस्थ चैतन्यम बुद्धि इज सुपरिम्पोज्ड, अधिष्ठानं कूटस्थ चैतन्यम, बुद्धिः अध्यस्था। अतः बुद्धिः उपाधिः, बुद्धि उपाधिना अवच्छिन्नं चैतन्यम कूटस्थ चैतन्यम। अतः कूटस्थं बुद्धेः कल्पितं कूटस्थ चैतन्यम। दृष्टान्ते घट जल स्थानीयं भवति। दृष्टान्ते घटः अस्ति, घटे जलम् अस्ति, तस्मिन् जले आकाशस्य प्रतिबिम्बः यथा भवति तद्वत् अत्र शरीरमस्ति, शरीरेषु बुद्धिः अस्ति, तस्यां बुद्धौ चैतन्यस्य, तस्यां बुद्धौ यत् चैतन्यं प्रतिबिम्बितं भवति, अथवा यत् चैतन्यम् अवच्छिन्नम् इव भवति, अवच्छिन्न चैतन्यं, तत् कूटस्थ चैतन्यम्। कूटस्थ चैतन्यं कः इति पूर्वश्लोके उक्तम्। अतः अत्र बुद्धिः उपाधिः इति उक्तम्। शुद्ध चैतन्ये कूटस्थ चैतन्ये बुद्धिः कल्पिता, कल्पना क्रियते। कल्पना इत्युक्ते अतः अविद्या, अविद्यया एव कल्पना संभवति। अविद्या कारणात् बुद्धिः कूटस्थे चैतन्ये कल्पिता। तत्र चित् प्रतिबिम्बकः भवति। कुत्र? कूटस्थे। कूटस्थः कूटस्थ चैतन्यम् अधिष्ठान चैतन्यम्, निर्विकार अधिष्ठान साक्षी चैतन्यं कूटस्थ चैतन्यम्। तत्र बुद्धिः इत्युक्ते उपाधिः। यद्यपि चैतन्यं सर्वत्र अस्ति, तथापि बुद्धौ अंतःकरणे चैतस्य प्रतिबिम्बः वर्तते, अतः कल्पिता।
कल्पिता इत्युक्ते अध्यासिता, अविद्यावशेन आरोपिता भवति। अद्या अविद्यावशेन बुद्धिः कूटस्थे आरोपिता, यथा रज्जौ सर्पः, रज्जौ सर्पः तद्वत्। तत्र कुत्र, तत्र इति तत्र चित् चित् प्रतिबिम्बकः, तत्र इत्युक्ते तस्यां बुद्धौ, बुद्धौ एव चैतन्यस्य प्रतिबिम्बः वर्तते, अतः तत्र तस्यां कल्पितायां बुद्धौ चित् प्रतिबिम्बकः, चित् इति चित् स्वरूपस्य कूटस्थ चैतन्यस्य यः प्रतिबिम्बः इत्युक्ते चिदाभासः अस्ति। चित् प्रतिबिम्बः इत्युक्ते चिदाभासः, रिफ्लेक्टेड कॉन्शियसनेस। चितः प्रतिबिम्बः चित् प्रतिबिम्बः, चित् प्रतिबिम्बः एव चित् प्रतिबिम्बकः, स्वार्थे कन् प्रत्ययः। चित् प्रतिबिम्बः बुद्धौ भवति। भवतु कथं जीवः संभवति, कूटस्थ चैतन्ये, कूटस्थ चैतन्ये अविद्यया, कूटस्थ तत्र कूटस्थ चैतन्ये अविद्यया, अविद्यावशात् बुद्धि कल्पिता, तस्यां बुद्धौ चैतन्यस्य प्रतिबिम्बः वर्तते। भवतु कथं जीवः संभवति, जीवस्य निर्माणं कथं भवति इति पृच्छेत्, बुद्धिः तु जडा एव, बुद्धेः स्वप्रकाशत्वम् अस्ति वा नास्ति, किन्तु बुद्धिः प्रकाशवत् इव भवति। कथं, यदा कूटस्थस्य प्रकाशे इयं बुद्धिः प्रकाशते, यथा चन्द्रस्य प्रकाशः नास्ति, सूर्यप्रकाशेन चन्द्रः प्रकाशवत् भवति, तद्वत् कूटस्थस्य प्रकाशे इयं बुद्धिः प्रकाशते। तस्यां बुद्धौ चैतन्यस्य प्रतिबिम्बः भवति, सः चिदाभासः इति उच्यते। चिदाभासः chaitanyam reflected in the buddhi, because of that buddhi as though becomes sentient, as though ayam eva chidabhasah, this chidabhasah, the problem starts. Ayam eva chidabhasah buddhya saha, along with the buddhi upadhi, तादात्म्यं प्राप्य स्थूल शरीरे प्राणानां धारणात् जीवः इति नाम प्राप्नोति। अतः जीवः इति उक्ते कः, चिदाभासः। This reflected chaitanyam having its abhimana with the tadatmyam, along with the buddhi, with the Stula Shariram, and Stula Shariram sustained by the prana, therefore that becomes Jivaha. Jivaha nama prapnoti, Chidavasaha, Jivaha nama prapnoti. Ataha Jivaha iti te kaha, Jivasya Treyaha Amshaha Santi. Kotastha Chaitanyam, that is Sakshi Chaitanyam, Buddhihi Upadhihi, Chidavasaha, Pratibimba, Pratibimbaha, Pratibimbita Chaitanyam. Jivaha kaha ityukte Kutastha Chaitanyam Buddhihi Chidabhasaha. Atava Chidabhasa eva Jivaha ityapi vaktum shakyate. Chidabhasa yada Chidabhasaha asti chet. Chidabhasa ityukte Tatra
कूटस्थ चैतन्यम अस्ति, बुद्धि उपाधिः अपि अस्ति। दृष्टान्ते घट स्थित जले आकाशस्य प्रतिबिम्बः जलाकाशः, अत्र जीवः इति उच्यते। भवतु अस्य जीवस्य संसारः कथं सम्भवति? प्राणानां धारणात् जीवः इति नाम लभते चिदाभासः। प्राणानाम् इत्युक्ते पञ्चप्राणानां, प्राणापान व्यान उदान समानानां तथा इन्द्रियाणामपि धारणात् पोषणात् जीवः इति नाम चिदाभासस्य जीव इति नाम भवति। सः जीवः चिदाभास विशिष्ट जीवः कथं संसारी भवति? संसार बन्धने किं कारणम्? अत्र आचार्यः विद्यारण्य स्वामिनः वदन्ति, सः संसारेण युज्यते। कूटस्थः तु असङ्गः निर्विकारः, तत् पूर्वमुक्तं। कूटवत् तिष्ठति इति कूटस्थः। अतः कूटस्थचैतन्यं निर्विकारं भवति, असङ्गं भवति। कूटस्थचैतन्यस्य संसारः संभवति वा? न संभवति। बुद्धिः तु जडा अस्ति। बुद्धिः जडत्वस्यापि सुख दुःखादि भोगः न संभवति। अतः बुद्धेः अपि संसारित्वं न संभवति, संसारः न संभवति। कूटस्थ चैतन्यस्यापि संसारः न संभवति, बुद्धेः अपि संसारः न संभवति। कूटस्थ चैतन्यस्य संसारः कथं न संभवति? कूटस्थः तु असङ्गः निर्विकारः, निर्विकारत्वात् असङ्गत्वात् तस्य संसारः न संभवति। बुद्धेः जडत्वात्, जडत्वस्य कथं संसारः संभवति? लोके बहूनि जडवस्तूनि सन्ति। जडवस्तूनां सुख दुःखादि भोगः दृश्यते वा? संभवति वा? न संभवति। तर्हि कः संसारी भवति? जीवः संसारी भवति। अयमेव जीवः चिदाभासः संसारी भवति। कथम्? अविद्यावशात् बुद्धेः ये धर्माः वर्तन्ते, यथा काम क्रोध लोभ मोह सुख दुःख अहंकार इत्यादीन् यान् धर्मान् वर्तते तान् सर्वान् आत्मनि मन्यते अविद्यावशात्। चिदाभासः जीवः अविद्यावशात् आत्मनि आरोप्य आत्मनः धर्माः इति मन्यते। कूटस्थस्य च किं भवति? कूटस्थ तत्चित् सच्चित् स्वरूपं। कूटस्थस्य सच्चित् स्वरूपं बुद्धौ मन्यते चिदाभासः जीवः। एतेन किं संभवति? अहं कर्ता अहं भोक्ता इति जीवः संसारेण युज्यते, बध्यते। बुद्धि dharmas are taken to be the dharmas of the Chaitanyam. The dharmas are taken to be that of the Atma. And kutastaha tu sachit swarupaka kutastasya api. Kutastha Chaitanyam, which is of the nature sat, which is chit. Now that seems to be of the dharma of the buddhi. For parasparam, that is adhyasaha. Tena aham karta
aham bhokta iti जीवः संसारेण युज्यते बध्यते अहं कर्ता अहं भोक्ता कर्तृत्वं कस्य अतो आत्मनः बुद्धेः अहम् आत्मा आत्मा कर्ता भवति चित् जड ग्रन्थिः संभवति अहम् इति आत्मा आत्मनः धर्मः बुद्धौ आत्मनः धर्मः बुद्धौ बुद्धेः धर्मः आत्मनि इति परस्परम् अध्यास कृत्वा जीवः संसारेण युज्यते संसारी भवति दृष्टान्त घटस्थ जलाकाशः घटजले कंपिते सति किं भवति घटाकाशस्य जलाकाशस्य when the water in the pot is shaken then what happens to the akasha which is reflected in the jalakasha that also seems to be shaken but it is never shaken akasha never shaken तथा एव बुद्धौ जायमानं विकारम् आत्मनि आरोप्य अहं सुखी अहं दुःखी इति जीवः मन्यते तेन संसारी भवति भवतु अस्य निवृत्तिः कथं संभवति संसारस्य निवृत्तिः विवेकद्वारा एव अस्य निवृत्तिः संसार निवृत्तिः इत्युक्ते मोक्षः संभवति विवेकज्ञानेन टीका एवं कूटस्थं व्युत्पाद्य कस्मिन् श्लोके पूर्वश्लोके कूटस्थः कः इति आचार्येण व्युत्पादितं भवति कः कूटस्थम् अधिष्ठानतया कूटस्थः वर्तते निर्विकारेण अधिष्ठानतया देहद्वयावचिन्नचेतनः कूटस्थः इति पूर्वश्लोके जीवस्य कूटस्थे कल्पिते बुद्धिः कल्पित बुद्धि प्रतिबिंबकत्वेन बुद्धि कल्पित बुद्धि प्रतिबिंबकत्वेन तत्पक्षपातित्वात् तं व्युत्पादयति in the kutastha chaitanya buddhi is aropita and the buddhi there is pratibimba of the kutastha chaitanya the status of being pratibimbaka the reflecting in the buddhi that kutastha chaitanya tat paksha patitvat tam utpadayati so there is mutual transfer of the properties pakshapatitvam ityukte paksha is side so pati is fall that is transfer of pakshapati so each supports the other each supports pakshapatin shabda each has got the support the falling of one thing on the other tat pakshapatitvat tam vyutpadayati kutastha iti tasya jiva abhideyatve it is called jiva abhideyatve nimittam aha the nimittam is karanam aha jiva shabdasya karanam aha prananam iti because by prana it is sustained prana of the sukshma sharira by which the sthula shariram is sustained absence of prana is death so kutastha atirikta jiva
kalpanam aprayojakamiti ashankya avikarinaha kutastasya samsara asambhavat nirvahartam saha angikartavyam iti aha samsamati. Without kutastha atirikta jiva kalpanam aprayojakam iti ashankya. So therefore kutastha, why Acharya says jivaha chidabhasa iti purvamuktam. But here kutastha atirikta, without kutastha chaitanyam, jiva kalpanam is aprayojakatvam. Jiva kalpanam, jiva is aprayojakatvam. Without kutastha chaitanya, jiva kalpanam anupayogi bhavati. Jiva kalpanam is yartam bhavati, not, it is aprayojakatvam. Aprayojakatvam means it is irrelevant. So therefore Acharya iti ashankya. Iti ashankya, if it is doubted. Therefore, here in this shloka Acharya says avikarinaha kutastasya. Kutastha chaitanya, which is avikari, doesn't undergo any change. Samsara abhavat, it doesn't have samsara. So therefore, samsara abhavat nirvahartam. Nirvahartam is nirvahartam. That is to bring in the samsaratvam, nirvahartam, for the purpose of this jivaha being the jivaha is possible only when there is kutastha chaitanya. Without kutastha chaitanya, how jivaha is possible? Therefore, kutastha doesn't have samsara. Buddhi also cannot be a samsari, jadatvat. So therefore, but jivaha is samsara. Therefore, if kutastha chaitanyam is a asamsari, buddhi is jada, that also asamsari, but there is samsari, jiva is there in between. Therefore, for the purpose of bringing that, saha angikartavya means, but kutastha chaitanyam, along with the buddhi upadhi and with the chidabhasa, that becomes jivaha angikartavya. So therefore jivaha samsarena iti yujyate. Prananam dharanat jivaha. The jiva which is sustained by the prana, samsarena yujyate. Jiva can be without being a samsari. Why it is not possible? It is because of avidya. There is adhyasa, kutaste buddhi kalpita, tatra chit pratibimbakaha. Chaitanyam, the buddhi which is kalpita and the kutastha, when it is kalpita, therefore buddhi becomes as though sentient. That is a property of the kutastha chaitanyam transferred to the buddhi as though. Similarly, buddhi dharma. Buddhi dharma is sharira. The buddhi includes shariram also. Is transferred to the kutastha chaitanyam. Therefore, paraspara adhyasa. Tatra buddha, even the chaitanyam is all pervading. Tatapi buddha tasya pratibimbakaha bhavati. Chidabhasaha. The chaitanyam which is reflected in the antakaranam, that is chidabhasaha, saha, in the shariram, stula shariram, only as long as stula shariram is intact, it will be active. And stula shariram has to sustain how? By prana dharanat, by prananam dharanat. Then chit pratibimba is there, the buddhi is there, and chit pratibimba is there. Chit pratibimba implies chitta also, that is kutastha chaitanyam. Therefore,
This is jivaha, and that jivaha, because of avidya born adhyasa samsarena yujyate, it is bound by samsara. Therefore, avikarinaha kutastasya samsara asambhavat. Therefore, we have to say that samsara is only for jiva, not for the Kutasa Chaitanyam. Therefore, Nirvahatam Saha Angikartavyaha Kaha Jivaha Angikartavyaha Jiva. Kutasa Chaitanyam is not a samsari. Therefore, Jivaha eva samsarena yujyate. Iti Tika. Next shloka, shloka number 24. Jalavyomna ghata khasho yatha sarvasthirohitaha. जलव्योम्नाकाशो जलव्योम्नाकाशो यथा यथा सर्वस्थिरोहितः सर्वस्थिरोहितः तथा जीवेन कूटस्थः सोऽन्योन्याभ्यास उच्यते. तथा तथा जीवेन जीवेन कूटस्थः कूटस्थः सोऽन्योन्याभ्यास सोऽन्योन्याभ्यास उच्यते उच्यते अन्योन्य अध्यास, म्यूचुअल सुपर इम्पोजिशन. दृष्टान्तेन सह अन्योन्य अध्यासः उच्यते अत्र. यथा जलव्योम्ना, जलव्योम्ना, व्योमन् शब्दस्य तृतीया जलव्योम्ना. जलव्योम्ना इत्युक्ते किं? जल कुत्र अस्ति? घटे अस्ति. घटजले आकाशः प्रतिबिम्बितः भवति. जलाकाशः. जलव्योम्ना इत्युक्ते जलाकाशः. जल प्रतिबिंबित आकाशः, तेन जलाकाश जल व्योम्ना. जल प्रतिबिंबित नभसा, जलस्य व्योम जल व्योम, तेन जल व्योम्ना. अथवा जलगतं व्योम आकाश. जलगतं व्योम जल व्योम, तेन जल व्योम्ना. इधर षष्ठी तत्पुरुष और तृतीया. जलस्य व्योम और जलगतं व्योम. जलगतं व्योम is better. That is vyoma akasha, which is reflected in the jala, which is in the pot. Jala vyomna. Jala vyomna, इत्युक्ते जलाकाशेन. जल व्योम्ना जलाकाशेन, जलाकाशम्. घटाकाशः सर्वः तिरोहितः भवति. यथा तिरोहितः भवति. घटे किमस्ति? घटाकाशः अस्ति. किन्तु घटाकाशः जलव्योम्ना जलाकाशेन यथा तिरोहितः भवति, तथा एव दृष्टान्त जीवेन कूटस्थः तिरोहितः भवति. सः एव अन्योन्य अध्यासः इति उच्यते. अन्योन्य अध्यासः. अन्योन्य अध्यासः म्यूचुअल सुपर इम्पोजिशन. अन्योन्य अध्यासः दृष्टान्त द्वारा आचार्य अत्र स्पष्टयति. कथं? कूटस्थः अस्ति. कूटस्थः निर्विकारः साक्षी चैतन्यम्. जीवः अंतःकरण प्रतिबिंबितं चैतन्यं. द्वयोः मध्ये कथं ब्रह्मवशात् तादात्म्यं संभवति इति आचार्येण अत्र उक्तम्. कूटस्थः अस्ति, जीवः अस्ति. द्वयोः तादात्म्यं, ब्रह्मवशात् तादात्म्यं कथं संभवति? तत्र अध्यासः, अन्योन्य अध्यासः. अन्योन्य अध्यासः इत्युक्ते
म्यूचुअल परस्परम वस्तूनां धर्म मिश्रणम अन्योन्य अध्यासः। घटः अस्ति, उदाहरणं दृष्टान्ते उक्तं, घटः अस्ति, तस्मिन् घटे किम् अस्ति, जलम् अस्ति, जलं पूरितं भवति। तत्र पूर्वम् अस्माभिः दृष्टं त्रयः आकाशः सम्भवति, त्रयः आकाशः सन्ति इति। महाकाशः, घटाकाशः, जलाकाशः। महाकाशः कः? यः आकाशः सर्वव्यापी, सः आकाशः महाकाशः। घटाकाशः यः महाकाशः भवति, सः घटेन आवृतः, परिच्छिन्नः, अवच्छिन्नः भवति, सः घटाकाशः। जलाकाशः इत्युक्ते किं? घटस्थिते जले यः आकाशः, साब्रनक्षत्रम् इति पूर्वमुक्तम्। घटस्थिते जले यः आकाशः, आकाशस्य प्रतिबिम्बः दृश्यते, सः आकाशः जलाकाशः। अत्र जल व्योम घटा जलव्योम घटाकाशयोः तिरोभावः कथं भवति इति दृष्टान्तपक्षे उक्त्वा दाष्टान्ते आचार्यः दाष्टान्तस्यापि स्पष्टयति। कथं? यथा घटः जलेन पूरितः भवति। यदा वयं घटं पश्यामः, तत्र किं दृश्यते? तत्र इत्युक्ते घटस्थित जले जलव्योम दृश्यते, जलव्योम दृश्यते, जलाकाशः दृश्यते। तत्र जलगतः प्रतिबिंब आकाशः इत्युक्ते जलाकाशः नक्षत्र नक्षत्रादिभिः सह भासते। तदा तस्मिन्नेव यः आकाशः घट आकाशः सः एव मूल आकाशः, मूल अवकाशः घटाकाशः वर्तते, सः किं भवति? सः तिरोहितः भवति। यदा वयं घटं पश्यामः, घटस्य अन्ते जलं वर्तते, तं पश्यामः, जलं पश्यामः, तत्र घटाकाशः तिरोहितः भवति, जलाकाशः जले प्रतिबिम्बितः आकाशः एव वयं पश्यामः किल। घटस्य अन्ते यः आकाशः अवकाशः आकाशः वर्तते, घटाकाशः, सः तिरोहितः भवति। तिरोहितः इत्युक्ते अदृश्यः। It is not, see, we don't perceive the pot space when we see the pot which has water. We see the akasha which is reflected in the waters of the pot. So what happened to the ghatakasha? Ghatakashasya ghataatirohanam, ghatakashah tirohitah bhavati. Tirohitah, it is covered. Achaditah. Ghatakashah jalakashena achaditah tirohitah. घटाकाशः घट अवच्छिन्न आकाश घटाकाशः, किन्तु घटाकाशः न दृश्यते, जलाकाशः एव दृश्यते। तिरोहितः, घटाकाशस्य तिरोहनं, तिरोहितः। तिरोहितः इत्युक्ते आच्छादितः, कवर्ड्, गुप्तः भवति, अदृश्यः भवति, तिरोहितः। We don't see the घटाकाश, we don't perceive. अस्माकं चक्षुभ्यां घटाकाशः न तो दृश्यते, किन्तु जलाकाशः एव दृश्यते। जले स्थिते आकाशः, तत्र साम्रनक्षत्रं दृश्यते, किन्तु मूलाकाशः, मूल अवकाशः तु घटाकाशः, घटाकाशः न दृश्यते।
घटाकाशः तिरोहितः भवति, जलाकाशः एव दृश्यते। तिरोहितः, तिरोहितः तिरस् तिरस्पूर्वक धा धातु ता प्रत्यय, धा बिकम ही, तथा ते ही इति सूत्रेण तिरोहितः आच्छादितः कवर्ड, तथा एव the same way, in the same way, in the दाष्टान्तिक पक्षे अपि शरीरं शरीरम् अस्ति, अस्माकं शरीरम् अस्ति, अस्माकं शरीरमपि एतावदेव भवति। अस्माकं बुद्धौ अंतःकरणे कूटस्थस्य प्रतिबिम्बः वर्तते। सः एव यः प्राणधारणात् जीवः इति उच्यते, प्राणधारणात् जीवः इति उच्यते इति उक्तं पूर्वश्लोके। अयं जीवः एव जागृत अवस्थायां व्यवहारः करोति। तत्र जीवानाम् अनुभवः भवति, अहं सुखी, अहं दुःखी, अहं मनुष्यः, अहं स्थूलः, अहं कृशः इति रूपेण। जीवस्य जीवभावेन यद्यपि नित्य शुद्ध बुद्ध मुक्तं साक्षी चैतन्यं कूटस्थः अस्ति, तथापि तदेव अधिष्ठानतया वर्तते। किन्तु जीवभावात्, जीवभावस्य आधिक्यात् किं भवति? तत् तत् कूटस्थचैतन्यं तिरोहितं भवति। कूटस्थं न जानाति, कूटस्थं तिरोहितं भवति। कूटस्थचैतन्यं तिरोहितं भवति, कूटस्थः तिरोहितः भवति। यथा घटाकाशः निर्विकारः अस्ति, तथा एव कूटस्थः अपि निर्विकारः। घटाकाशः यथा तिरोहितः भवति जलाकाशेन, तद्वत् अस्माकं शरीरे कूटस्थः अस्ति, किन्तु कूटस्थः आत्मा अस्ति, किन्तु किं भवति? जीवभावेन जीवः चिदाभासेन तिरोहितः भवति। घटे जलम् अस्ति, शरीरे अंतःकरणं मनः बुद्धिः अस्ति, उपाधि। तस्मिन् अंतःकरणे कूटस्थस्य प्रतिबिम्बः भवति, सः जीवः अथवा चिदाभासः उच्यते। इदानीं यः अयं जीवः यदा कार्यं करोति, कूटस्थ साक्षी, कूटस्थः कूटस्थस्य कर्म न संभवति, साक्षी चैतन्यस्य कर्म न संभवति, किन्तु जीवः कार्यं करोति। अहं कर्ता, अहं भोक्ता इति जीवः वदति। किम् अभवत्? कूटस्थ चैतन्यस्य स्वरूपं, कूटस्थस्य स्वरूपं तत् तिरोहितं भवति। कूटस्थ चैतन्य कूटस्थस्य कूटस्थ चैतन्य बलेन एव जीवः यद्यपि जानाति, करोति, तथापि अहं कर्ता, अहमेव भोक्ता इति अपि वक्तुं शक्यते। किन्तु तत्र अहं कर्ता, अहं भोक्ता इति यदा वदति, तत्र अहं साक्षी इति न मत्वा, अहं साक्षी इति मत्वा, अहं जीवः इति मत्वा, अहं कर्ता, अहं भोक्ता इति वदति। तदेव तिरोहनम्। कूटस्थ चैतन्यं तिरोहितं भवति चिदाभासेन जीवेन, तथा जीवेन कूटस्थः। जीवेन कूटस्थः इत्युक्ते जीवेन कूटस्थः तिरोहितः भवति। जीवेन कूटस्थः, जीवेन इत्युक्ते बुद्धि अवच्छिन्न चिदाभासेन, चिदाभासेन। यथा जलव्योम्ना घटाकाशः तिरोहितः, तथा जीवेन चिदाभासेन कूटस्थः तिरोहितः। कूटस्थ is not appreciated, is not seen,
even though it is Kutastha, even though it is Ghatakasha only, Ghatakasha is not seen because it is occupied by the water and there is reflection of the the reflection. That reflection alone we see. Same way here also. यद्यपि कूटस्थ चैतन्य अधिष्ठान भूत चैतन्यम साक्षी चैतन्यम वर्तते किंतु तिरोहितं भवति तच्चैतन्यं निर्विकारः साक्षी आत्मा कूटवत् निश्चलः आत्मा तत्तु जीवेन जीवः चिदाभासेन बुद्धि अवच्छिन्न चिदाभासेन अहंकारेण तिरोहितः भवति अयमेव परस्परं सह मिश्रण रूप भ्रमः अध्यासः अन्योन्य अध्यासः अथवा तादात्म्य आरोपः परस्पर तादात्म्य आरोपः भ्रमः अथवा इतरेतराध्यासः म्यूचुअल सुपर इंपोजिशन उच्यते देयर इज म्यूचुअल सुपर इंपोजिशन अतः तिरोभावस्य कारणं किम् अन्योन्य अध्यासः अन्योन्य अन्य अन्य अन्यस्य अन्यस्मिन् अध्यासः यथा तप्त लोह पिंडम वर्तते रेड हॉट आयरन बॉल तत्र लोहः अस्ति अग्निः अस्ति अग्नेः धर्मः किं दाहकत्वं लोहस्य धर्मः गोलत्वं दट् स्फियर्नेस् स्फियर तत्र अग्नेः धर्मः लोहे लोहस्य धर्मः अग्नौ कल्प्यते अतः एव उच्यते तप्तलोह पिण्डः इति तत्र तद्वत् अत्रापि चिदाभास कूटस्थ चिदाभासयोः परस्पर अध्यासः यथा तप्त लोहपिण्डयोः भवति अन्योन्य अध्यासः तद्वत् कूटस्थस्य यत् चेतनत्वम् अस्ति सत्यत्वम् अस्ति सत्यचित् ततो जीवे बुद्धौ आरोप्यते येन किं संभवति या बुद्धिः जडा आसीत् इदानीं चेतना इव भासते बुद्धिः तु जडा एव बुद्धिः तु जडा एव किन्तु कूटस्थस्य चेतनत्वं बुद्धौ आरोप्यते यदा आरोप्यते तदा बुद्धिः चेतना इव भासते बुद्धेः चेतनत्वम् आगच्छति तद्वत् जीवस्य ये धर्माः सन्ति जन्म मरण इत्यादि धर्माः काम क्रोध सुख दुःख जन्म मरण इत्यादि ये धर्माः सन्ति जीवस्य तत्तु अविकारणिकूटस्थे आरोप्यन्ते आरोप्य आत्मा संसारी इव भासते आत्मा कदापि संसारी न भवति किन्तु संसारी इव भासते कूटस्थः निर्विकारः सत्यचित् स्वरूपः अमूर्तः जडः तु दृश्यः परिच्छिन्नः अतः द्वयोः परस्परं तादात्म्य भ्रमः इत्युक्ते अन्योन्य अध्यासः भवति सहैव अन्योन्य अध्यासः अतः जीवः यावत् पर्यन्तं कूटस्थ स्वस्य कूटस्थ स्वरूपं न जानाति तावत् पर्यन्तं संसारे भ्रमति एव अतः विवेकद्वारा एव विवेकेन एव यथा जलाकाश रूपः जीवः स्वस्य कूटस्थ स्वरूपं जानाति तदा एव भ्रमः नश्यति मुक्तिः अपि संभवति यावत् पर्यन्तं भ्रमः न नश्यति तावत् पर्यन्तं संसारे एव भ्रमति संसारेण जीवः युज्यते तदेव अस्य श्लोकस्य अर्थः इदानीं टीकाकारः ननु जीव अतिरिक्तः कूटस्थः अस्ति
चेत् किम् इति न प्रतिभासते इति आशंक्य जीवस्य पूर्वपक्षी अथवा आशंका विद्यार्थिनाम् आशंका जीवानाम् अतिरिक्तः कूटस्थः अस्ति चेत् if kutastha is there apart from jiva, then why that it doesn't shine na pratibhasate iti ashankya? Why? Because jivena tirohitatvat, because it is covered by jivena tirohitatvat. Sadrishtantam aha, along with drishtantam, drishtantena saha acharyaha aha. Tirohitatvat, achaditatvat, it is covered like clouds covering the sun. It is avarana. Avarana is tirohanam. Nanu, etat tirodhanam, this covering, na kvapi shastre pratipaditam, it is not said in anywhere in the shastram, iti ashankya. Tasya anyonya adhyasa shabdena abhidhanam anyonya shabdena abhidhanat ma eva mityaha. It is said anyonya adhyasaha. Shastram is not in the Upanishad, but in the Prakarana Grantha and even Brahma Sutra, Adhyasa Bhashya, Anyonya Adhyasa, it is talked about. So, Anyonya Adhyasa Shabdena Abhidhanat Ma Eva Mityaha. By Anyonya Adhyasa, it is talked about in the Shastra. Shastra may not Upanishad. The Bhashyam, etc. Saha Anyonya Adhyasa iti uchyate. Bhashyadi uchyate, Bhashyadishu iti sheshaha in the Bhashyam, etc. Okay, then next shloka. I think we will see the next class. Om Purnamadav Purnamidham Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate. Om Shanti Shanti Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om. Dhanyavadaha. ಧನ್ಯವಾದ. ಧನ್ಯವಾದ ಗುರುಜಿ. ಧನ್ಯವಾದ ಶಾಂಜಿ. धन्यवाद.